एतावता व्यवहारात् शक्तिग्रहः कथं भवति इति सप्त अनुमान क्रमेण अस्माभिः अवधारितम्। तत्र च व्यवहारात् शक्तिग्रहः भवति इति अमुम् अंशमादायैव प्राभाकराणां कश्चन विशेषः अस्ति। सः विशेषः इतः परम् अत्र अनुद्यते ग्रन्थे। प्राभाकरास्तु किं वदन्ति, शाब्दबोधः जातः वा न वा इति तत् कार्यं दृष्ट्वैव अनुमातुं शक्यते। प्रवृत्तिनिवृत्तिभ्यामेव शाब्दबोधः जातो वा न वा इति ज्ञातुं शक्यते। प्रवृत्तिश्च सर्वापि कार्यताज्ञानेनैव भवति, कृतिसाध्यताज्ञानेनैव भवति। तद् प्रायः पूर्वं गतमपि स्यात् तद्विधिवादि कृतिसाध्यताज्ञानं प्रवर्तकम् इत्यादिकं सर्वं। तर्हि न जातः एवं। तर्हि कार्यताज्ञानादेव प्रवृत्तिः वा निवृत्तिः सम्भवति। शाब्दबोधः जातः इत्यत्र च प्रवृत्तिनिवृत्त्यादिरूपं कार्यमेव लिङ्गं, तस्मात् तेन ज्ञायते सा च प्रवृत्तिः वा निवृत्तिः यत्र कार्यवाचकं पदमस्ति तद्वाक्यसत्त्वे एव उपलभ्यते। तस्मात् कार्यवाक्यैः एव शाब्दबोधः भवति। कार्यवाचकपदघटितानि यावन्ति वाक्यानि सन्ति, यानि वाक्यानि सन्ति तैः वाक्यैः एव शाब्दबोधः भवति। सिद्धपरवाक्यैः शाब्दबोधो न भवति, शाब्दबोधः न भवति। न भवति इति कारणात् प्रकृते तस्य कः सम्बन्धः इत्युक्तौ कोशात् शक्तिग्रहः इति वा उक्तम्, आप्तवाक्यात् शक्तिग्रहः इत्यादिकं यद् भवता उक्तम्, अत्र सर्वत्रापि शक्तिग्रहः शाब्दबोधात्मकः अस्ति। शाब्दबोधस्तु कार्यवाक्यादेव भवति। इदं सर्वं सिद्धवाक्यरूपमस्ति, तेन शाब्दबोधः न सम्भवति। तर्हि कथं शक्तिग्राहकप्रमाणत्वेन तेषां सर्वेषाम् उपन्यासः कृतः इति जिज्ञासा भवति। एवम् एतादृशशङ्कां बुद्धौ निधाय अत्र अग्रे ग्रन्थः प्रवृत्तः। बीजं तु इदमेव अस्ति, कार्यवाक्यैः एव शाब्दबोधः भवति, सिद्धवाक्यैः शाब्दबोधः न भवति इत्यत्र प्रमाणं कार्य अनुपलब्धिः इति। शाब्दबोधः जायते इत्यत्र तज्जन्यं कार्यम् उपलभ्यते, शाब्दबोधो न जायते कार्य अनुपलम्भात् इति। यदि शाब्दबोधः स्यात् तर्हि तत्प्रयुक्ता प्रवृत्तिः वा निवृत्तिः वा ज्ञातुं शक्येत, सा न ज्ञायते इति कारणात् तत्र शाब्दबोधो न जायते। तर्हि शाब्दबोधः नियमेन कार्यताविषयकः वर्तते। यस्मादेवं प्रमाणं यदस्ति, शाब्दबोधसत्त्वे प्रमाणं यदस्ति तन्नियमेन कार्यताविषयकमेव शाब्दबोधं यदि साधयति तर्हि पदानां शक्तिः अपि कार्यताविशिष्टे एव वर्तते। यस्मात् नियमेन कार्यताविषयकत्वं शाब्दबोधस्य, अत एव तत्प्रयोजकपदानां शक्तिः अपि कार्यताविशिष्टे एव। इदं बुद्धौ निधाय इतः परं शङ्का वर्तते इति। पश्यन्तु कथमस्ति। आरम्भे तु व्यवहारविषये एव अस्ति। एवं व्यवहारादपि यथा प्रयोजकवृद्धेन घटमानय इत्युक्तं तच्छ्रुत्वा प्रयोज्यवृद्धेन घटः आनीतः, तदवधार्य पार्श्वस्थः बालः घटानयन रूपं कार्यं घटमानय इति शब्दप्रयोज्यम् इत्यवधारयति। ततश्च घटं नय गामानय इत्यादि वाक्यात् आवापोद्वापाभ्यां घटपदानां कार्यान्वितघटादौ शक्तिं गृह्णाति। अयमंशः तन्मत अनुवादकः वर्तते। यस्मात् प्रवृत्तिनिवृत्तिभ्यां शाब्दबोधः जातः इति निर्णीयते, सा च प्रवृत्तिः निवृत्तिः वा कृतिसाध्यताज्ञानेनैव जायते। तस्मात् शाब्दबोधोऽपि नियमेन कृतिसाध्यताविषयकः एव। कृतिसाध्यत्वं कार्यत्वम् एकमेव। त्रिशाब्दबोधोऽपि नियमेन कार्यताविषयकः एव। कार्यताविषयकश्चेत् शाब्दबोधप्रयोजकपदानां शक्तिः अपि कार्यताविशिष्टे एव। तस्मादुच्यते पदानां कार्यान्विते एव शक्तिः। घटपदस्य कार्यान्विते घटे शक्तिः, गोपदस्य कार्यान्विते गविशक्तिः, एवमेव वक्तव्यं। तर्हि
कार्यान्वितत्वं परम् इदानीं यदा पदार्थानाम् आलोचनं भवति तदा गाम् आनय इत्यादौ प्रकृते आख्यातेन बुध्यमानम् इदं कार्यत्वं साक्षात् धात्वर्थेन सह सम्बद्धं वर्तते। गोकर्मकम् आनयनं गामानय इत्यादौ गोकर्मकम् आनयनं कृतिसाध्यं, तर्हि कृतिसाध्यत्वं साक्षात् आनयने वर्तते। कर्मत्वे स्वाश्रय निरूपितत्वसम्बन्धेन वर्तते। स्वं कृतिसाध्यत्वं स्वाश्रयः धात्वर्थः तन्निरूपितत्वं कर्मत्वे वर्तते। यदि कर्मत्वम् अपि परम्परया कार्यता विशिष्टं, कार्यता संबंधी। गोपदार्थोऽपि स्वाश्रय धात्वर्थ निरूपित कर्मतावत्ता संबंधेन कार्यता विशिष्टः। तस्मात् किम् उच्यते, सर्वेषां पदानां साक्षात् परम्परया वा कार्यता विशिष्टे एव शक्तिः। कार्यत्वं क्वचित् साक्षात् संबद्धं, क्वचित् परम्परया संबद्धं, परन्तु सर्वोऽपि पदार्थः कार्यता विशिष्टः एव अस्ति। तस्मात् कार्यान्विते शक्तिः इत्यस्य अन् इत्यादौ अन्वितत्वं साक्षात् परम्परा साधारणं संबद्धत्वम् एव। धात्वर्थे अन्वितत्वं साक्षात् संबंधेन, धात्वर्थातिरिक्ते परम्परा संबंधेन। धात्वर्थद्वारकः सम्बन्धः, स्वाश्रय निरूपितत्वं, स्वाश्रय अनुकूलत्वं, स्वाश्रय अनुकूल व्यापारवत्ता, स्वाश्रय निरूपित कर्मतादिवत्ता, एतादृशाः सम्बन्धाः। गाम् इत्यादौ यदि प्रातिपदिकार्थवृत्ति एकत्व पर्यन्तं गन्तव्यं चेत् स्वाश्रय धात्वर्थ निरूपित कर्मत्ववद् गोवृत्तित्वम् एतावत्पर्यन्तं सम्बन्धः वक्तव्यः। अयमपि परम्परा सम्बन्धः अस्ति, परन्तु परम्परा सम्बन्धेनैव इदम् एकत्वं कार्यत्व विशिष्टं वर्तते। तस्मात् एकवचनस्य कार्यान्विते एकत्वे शक्तिः, द्विवचनस्य कार्यान्विते द्वित्वे शक्तिः, बहुवचनस्य कार्यान्विते बहुत्वे शक्तिः। गवादिपदानां कार्यान्विते गवादौ शक्तिः, द्वितीयादीनां कार्यान्विते कर्मत्वादौ शक्तिः, धातूनां कार्यान्विते व्यापारे शक्तिः, आख्यातस्य कार्यान्विते कृतौ वा व्यापारे यः कोऽपि अर्थः भवतु सर्वोऽपि कार्यान्वितः एव अपेक्षते। विशेषणं तत्र एकमेव कार्यान्वितत्वं। कुतः? यस्मात् शाब्दबोधः कार्यवाक्यैः एव भवति, सिद्धवाक्यैः न भवति इति बुद्धौ निधाय इतः परं ग्रन्थः प्रचलति। इत्थञ्च भूतले नीलो घटः इत्यादि शब्दात् न शाब्दबोधः। कुतः न शाब्दबोधः? घटादिपदानां कार्यान्वित घटादिबोधे सामर्थ्यावधारणात् कार्यताबोधं प्रति च लिङ्गादीनां सामर्थ्यात् तदभावात् इति। तथा च अत्र किञ्चित् पूर्वं ज्ञातव्यं भवति, अयं यः पक्षः अस्ति, अयं पक्षः द्विविधां शक्तिं बुद्धौ निधाय प्रवृत्तः। एका अस्ति स्मारिकी शक्तिः, एका अस्ति आनुभविकी शक्तिः इति। एका अस्ति स्मारिकी, अपरा अस्ति आनुभविकी शक्तिः। स्मारिकी या शक्तिः वर्तते स्मरणजनकी भूता, सा शक्तिस्तु तस्य तस्य पदस्य तत्तदर्थविशेषे एव अस्ति। तत्कथम् इति इदानीं पश्यामः। यथा गामानय इति वाक्यमस्ति, एतद्वाक्यात् अग्रे गोपदेन गोः उपस्थितिः, द्वितीयया कर्मत्वस्य धातुना आनयनस्य आख्यातेन कृतेः तत्र लकारः अस्ति, लकारेण कार्यत्वस्य उपस्थितिः जाता। उपस्थितिः एतेषां सर्वेषां पदार्थानां वर्तते। उपस्थितिः अन्या, शाब्दबोधः अन्यः। एवं जायमाना उपस्थितिः प्रत्येकम् अर्थस्य वर्तते, शाब्दबोधस्तु नियमेन कार्यता विषयकः एव अस्ति। एवं शाब्दबोधस्तु नियमेन कार्यता विषयकः एव अस्ति। शाब्दबोधस्य कार्यता विषयकत्वे प्रयोजकं किम् इत्युक्तौ कार्यता विषयिणी उपस्थितिः। उपस्थितः अर्थः शाब्दबोधे पदार्थविधया भासते। यावत्पर्यन्तं पदार्थः उपस्थितः न भवति तावत्पर्यन्तं तस्य शाब्दबोधे भानं न भवति। कार्यत्वस्य यदि शाब्दबोधे भानम् अपेक्षते चेत् कार्यत्वस्य पदेन उपस्थितिः अपेक्षते। केन पदेन कार्यत्वस्य उपस्थितिः भवति इत्युक्तौ लिङ्गा उपस्थितिः भवति। लिङ्गा स्मरणप्रयोजकशक्त्या कार्यत्वस्य उपस्थितिः भवति। लिङ्गा स्मरणप्रयोजकशक्त्या कार्यत्वस्य उपस्थितिः भवति। उपस्थितं कार्यत्वम् अग्रे शाब्दबोधे भासते। एवम् उपस्थितं कार्यत्वम् अग्रे शाब्दबोधे भासते। यावत्पर्यन्तं
स्मारिकी शक्ति स्वीय कार्य न करोति तावत्पर्यन्तम् आनुभविकी शक्ति निष्प्रयोजना तया किमपि कर्तुं न शक्यते यावत्पर्यन्तं पदार्थाः न सन्ति तावत्पर्यन्तं तया शक्त्या कार्यमेव कर्तुं न शक्यते पदार्थसमर्पणं स्मारिकीया शक्तिः अस्ति तया क्रियते तस्मात् इदानीं भूतले नीलो घटः इत्यादि सिद्धवाक्यानि यानि सन्ति तैः शाब्दबोधः किमर्थं न भवति इत्युक्तौ शाब्दबोधः नियमेन कार्यता विषयकः एव भवति एवं कार्यता विशिष्ट पदार्थ विषयक आनुभाविकी शक्तिः तदैव कार्यं करोति यदा कार्यत्वस्य उपस्थितिः अस्ति कार्यत्वस्य उपस्थितिः नास्ति चेत् इयं शक्तिः निष्फला किमपि न करोति कार्यत्वस्य उपस्थितिश्च कथं भवति लिंगा भवति स्मारिकी शक्तिः यावत्पर्यन्तं स्वीयम् अर्थं न समर्पयति तावत्पर्यन्तम् आनुभाविकी शक्तिः कार्यं न करोति तर्हि यत्र अर्थसमर्पणं नास्ति तत्र कार्यं भवति वा न भवति अत एव नीलो घटः भूतले नीलो घटः अस्ति इत्यादि सिद्धवाक्यात् उपस्थितिमात्रं भवति शाब्दबोधः न भवति कुतः भूतल इत्यादि पदानां स्मारिकी शक्तिः भूतलादौ वर्तते तया कार्यकरणे बाधकं किमपि नास्ति भूतलादिपदानां या आनुभाविकी शक्तिः वर्तते सा शक्तिः परं कार्यता उपस्थितिम् अपेक्षते कार्यता उपस्थितिः नास्ति चेत् इयं शक्तिः निष्प्रयोजना तस्याः कार्यकारित्वं नास्ति तस्मादेव यद्यपि घटादिपदानां कार्यान्विते घटे शक्तिः इति उक्तम् अत्र शक्तिपदेन आनुभाविकी शक्तिः विवक्षिता घटादिपदानाम् आनुभाविकी शक्तिः कार्यान्विते एव वर्तते अनुभवजनकीभूता शक्तिः कार्यान्विते एव घटादौ वर्तते स्मारिकी शक्तिः परं तत्तदर्थे पृथक् पृथक् वर्तते घटपदस्य घटे शक्तिः पटपदस्य पटे शक्तिः धातोः व्यापारे शक्तिः आख्यातस्य कृतौ शक्तिः तत्र कुत्रापि स्मारकशक्तौ विवादो नास्ति शाब्दबोधः भवति वा न वा इत्यत्रैव विवादः प्राभाकरैः किम् उच्यते सिद्धवाक्येन शाब्दबोधः न भवति पदार्थोपस्थितिमात्रं भवति पदार्थोपस्थितेः वारणं न क्रियते पदार्थोपस्थितिः भवति सामग्री नास्ति इति कारणात् शाब्दबोधः परं न भवति अन्यैः तत्र शाब्दबोधोऽपि स्वीक्रियते एतैस्तु उच्यते तत्र शाब्दबोधो न भवति तदर्थं किं कृतं शक्तिद्वयं स्वीकृतम् आनुभाविकी शक्तिः स्मारिकी शक्तिः आनुभाविकी शक्तिः कदा कार्यं करोति यदा कार्यत्व उपस्थितिः अस्ति तदैव कार्यत्व उपस्थितिः कदा भवति यदा कार्यत्ववाचकं कार्यत्वे स्मारिकी शक्तिः यस्य पदस्य वर्तते तत् पदमस्ति चेदेव तत्पदं किं लिङ् लोट् तव्य इत्यादिकं तत् नास्ति इति कारणात् भूतले नीलो घटः अस्ति इति वाक्यात् उपस्थिताः पदार्थाः परन्तु कार्यत्वोपस्थितिः नास्ति कार्यत्वोपस्थितिः नास्ति इति कारणात् सामग्र्यभावात् अग्रे शाब्दबोधो न भवति याति इत्युक्तौ गच्छति इति न विवक्षितं कार्यत्वं कृतिसाध्यत्वं विध्यर्थः इति उच्यते खलु सः अत्र विवक्षितः अस्ति विधित्वम् आख्यातसामान्यस्य नास्ति लिङ् लोट् तव्य तेषामेव खलु अस्ति तर्हि याति इत्यादौ विधित्वाभावात् कार्यत्वस्य उपस्थितिः नास्ति तस्मात् शाब्दबोधः न भवति पदार्थोपस्थितिः भवति चेत् इष्टापत्तिः क्लेशो नास्ति शाब्दबोधस्तु न जायते अत एव खण्डनं यदा क्रियते अस्य पक्षस्य तदा किम् उच्यते सिद्धवाक्यादपि शाब्दबोधः दृष्टः अस्ति तत्प्रयुक्तं कार्यं दृश्यते इति कारणात् एवम् एतत् पक्षस्य अत एव मया आरम्भे एव उक्तम् एतत् पक्षस्य उत्थाने बीजं किमस्ति शाब्दबोधः जातः इत्यत्र प्रवृत्तिः वा निवृत्तिः वा प्रमाणम् एवं तत्प्रयुक्तं कार्यं प्रमाणं तच्च फलं कार्यं यदस्ति तत्फलं कार्यवाक्यस्थले एव दृश्यते तस्मात् फलं प्रवृत्तिः वा निवृत्तिः फलं दृष्ट्वा अनुमातव्यं पूर्वं शाब्दबोधः जातः इति अत एव यदा अस्य पक्षस्य खण्डनं क्रियते तदा किम् उच्यते च यत्र अपुत्रस्ते जातः इति वाक्यमस्ति वाक्यं श्रुत्वा अग्रे मुखप्रसादः दृश्यते फलं किञ्चित् जातं तत्र एवं तर्हि सिद्धं वाक्यं स्वीकृत्य किम् अस्माभिः दर्शनीयमस्ति कार्यवाक्यैः एव शाब्दबोधः भवति इति यः नियमः कृतः भवता सः नियमः नास्ति इति खण्डनं क्रियते यस्मात् सिद्धवाक्यश्रवणेनापि शाब्दबोधः जातः इत्यत्र प्रमाणं किञ्चित् अस्ति तत् प्रमाणमस्ति मुखप्रसाददर्शनम्
अथवा कन्याते गर्भिणी इत्यादौ मुखमालिन्य दर्शनम्। एवं तर्हि अस्य पक्षस्य बीजं किमस्ति? इदं बीजं, खण्डनं किमस्ति? इदं खण्डनं। मूले एव अस्माभिः कुठारः स्थाप्यते। एवम् अतएव आरम्भे इदं तत्र पङ्क्तौ नास्ति। पंक्तिः कथम् अस्ति साक्षात् पश्यतु। ततश्च घटं नय गामानय इत्यादि वाक्यात् अवापोद्वापाभ्यां घटादिपदानां कार्यान्वित घटादौ शक्तिं गृह्णाति इत्थञ्च भूतले नीलो घटः इत्यादि शब्दात् न शाब्दबोधः। कुतः? पंक्तौ किमपि नास्ति। इदम् एवं रीत्या वर्णनीयं भवति। अग्रे यदा अस्य खण्डनं क्रियते तन्न किं प्रथमतः कार्यान्वित घटादौ शक्त्यवधारणेऽपि लाघवेन पश्चात् तस्य परित्यागौ चित्यात् अत एव चैत्रपुत्रस्ते जातः कन्याते गर्भिणी इत्यादौ मुखप्रसाद मुखमालिन्याभ्यां सुखदुःखे अनुमाय तत्कारणत्वेन परिशेषात् शाब्दबोधं निर्णीय अयम् अंशः तत्र युक्तिं प्रदर्शयति। पूर्वं पूर्वपक्षस्य आशयः कः इति प्रदर्शयति। एवं मुखप्रसाद मालिन्य रूपं कार्यं दृष्ट्वा तत् कारणम् अनुमातव्यम् अस्माभिः। तर्हि कार्येण कारणस्य अनुमानं वर्तते। कारणं शाब्दबोधः इति ज्ञायते। तर्हि शाब्दबोधः जातः इत्यत्र प्रमाणं किं? तस्य कार्यं। तत् कार्यम् अस्माभिः दृश्यते। तत्रैव सः वदति इदं कार्यदर्शनं केवलं कार्यवाक्यस्थले एव अस्ति इति बुद्धौ निधाय पूर्वपक्षः। सिद्धान्तस्तु न सिद्धवाक्यस्थलेपि एवं कार्यदर्शनं वर्तते। उदाहरणं प्रदर्शितम्। इत्येव तत्र शाब्दबोधो न जातः इत्येव तस्य आशयः। एवम् अत एव सः किं करोति? कार्यपदेन विशिष्य प्रवृत्तिनिवृत्तिरूपमेव कार्यं स्वीकृतवान्। पश्यतु, शाब्दबोधः जातः इत्यत्र किं प्रमाणं? प्रवृत्तिः वा निवृत्तिः दृश्यते खलु। एवं वाक्यं प्रयुक्तं सः तत् कार्यं करोति। प्रवृत्तिः वा निवृत्तिः। अत एव सः सर्वत्रापि उदाहरणत्वेन कार्यवाक्यमेव स्वीकरोति। तदेव खलु अस्माकम् अस्य उदाहरणत्वेन अस्ति। अग्रे वारणार्थं तदपि स्वीकर्तुं शक्यते, श्रमो नास्ति। एवम् अत एव किं कृतं तेन? सः शाब्दबोधं केवलं वारयति। अत एव मया शक्तिद्वयम् अत एव प्रदर्शितं खलु। स्मारिकी शक्तिः अन्या, आनुभाविकी शक्तिः अन्या। स्मारिकी शक्तिः स्वकीयं कार्यं करोति। पदार्थोपस्थितिः तत्र भवति। पदार्थोपस्थितिपर्यन्तं सोऽपि सहते, तद्वारयितुं न शक्यते। अग्रे परं किं वक्तव्यं? काव्यादिषु चेत् तेन किं वक्तव्यं भवति? मानसिकः बोधः, मानसबोधः, अनुमानम् इत्यादिकं वक्तव्यं भवति। तदादाय अग्रे किञ्चित् समर्थनीयं भवति। शाब्दबोधस्तु न भवति। कुतः? एवं कार्यकारणभावः अस्ति इति। एवं रीत्या तत्र समर्थनं कर्तव्यम्। मानसिकं ज्ञानं शाब्दबोधो न। मानसबोधः इत्युक्तौ बोधशब्देन ज्ञानं विवक्षितं तत्र, तावदेव। तस्य शाब्दबोधत्वं नास्ति, तद् अन्यत् किञ्चित् ज्ञानम् इति। मानसपरामर्शः इति यथा उच्यते तथा मानसिकः कश्चन बोधः अग्रे संस्कारोद्बोधेन जायते इति। सः स्मरणं यथा भवति, प्रत्यभिज्ञा यथा भवति, तद्वदेव एकं ज्ञानं। शाब्दबोधः न सः इति। तस्मात् तर्हि इदं सर्वं बुद्धौ निधाय कार्यान्विते पदानां शक्तिः इति अयं पक्षः प्रवृत्तः। अस्य खण्डनमपि इदानीम् अस्माभिः दृष्टमेव। एतादृशस्थलेषु शाब्दबोधः जायते। तर्हि कार्यत्व अविषयकोऽपि शाब्दबोधः यदि अनुभवसिद्धश्चेत् पदानां कार्यत्वान्विते शक्तिः इति पक्षः कथमपि न तिष्ठति। तस्मात् पदानां कार्यत्वान्विते शक्तिः न, अपि तु केवलं घटादावेव शक्तिः शुद्धे तत्तज्जात्याकृति विशिष्टे इतिहास सिद्धान्तः स एव। इत्थञ्च भूतले नीलो घटः इत्यादि शब्दात् न शाब्दबोधः घटादिपदानां कार्यान्वित घटादिबोधे सामर्थ्यावधारणात्। केवलम् अत्र सामर्थ्यम् इत्येव पदं प्रयुक्तमस्ति। घटादिबोधे घटादिपदानां सामर्थ्यम् अवधारितम्। अत्र सामर्थ्यशब्देन आनुभाविकी शक्तिः विवक्षिता। कार्यत्वान्वित विषयक शाब्दबोधे पदस्य शक्तिः। पदेन कार्यत्वान्वित विषयकः एव शाब्दबोधः भवति इति तस्य आशयः। लिङ्गादीनां सामर्थ्य पश्यतु किं कृतं? घटादिपदानां कार्यान्वित घटादिबोधे सामर्थ्यावधारणात्
कार्यताबोधं प्रति च लिंगादीनां सामर्थ्यात् अत्र सामर्थ्य शब्देन स्मारिकी शक्तिः विवक्षिता। कार्यताबोधं प्रति स्मारिकी शक्तिः लिंगादीनामेव अस्ति इति। कार्यता विषयकः बोधः अन्यः, कार्यतान्वित विषयकः बोधः अन्यः। कार्यतान्विताः तत्तत्पदार्थाः ते सर्वेपि इति न शाब्दबोधः इति केचित् तन्न प्रथमतः कार्यान्वित घटादौ शक्त्यवधारणेपि लाघवेन पश्चात् तस्य परित्यागौ चित्या कार्यान्वित घटत्वापेक्षया शुद्धं घटत्वं लघुभूतम्। यद्यपि कार्यान्विते शक्तिः वर्णयितुं शक्यते तथापि तत्पक्षे शक्यतावच्छेदके गौरवं भवति। कार्यान्वित इत्यत्र अन्वितत्वम् एकं नास्ति, क्वचित् साक्षात् सम्बन्धः क्वचित् परम्परा सम्बन्धः, तर्हि एकविधम् अन्वितत्वं नास्ति इति कारणात् अन्वितत्वस्यापि भेदात् एका शक्तिः वक्तुं न शक्यते। तस्मात् कार्यान्वित घटत्वे घटे शक्तिस्वीकारापेक्षया शुद्धे घटे शक्तिस्वीकारे लाघवम्। अतः लाघवात् कार्यान्वित घटादौ शक्तिः न स्वीक्रियते। भवतु तर्हि कार्यांशं त्यजामः, अन्वित घटे शक्तिः भवतु इत्यपि एकः पक्षः अस्ति। एतत् पक्षस्य उत्थाने किं बीजम् इत्युक्तौ शाब्दबोधे यो यः विषयः तस्य पदेन उपस्थितिः अपेक्षते एवं यदि अस्माभिः कार्यकारणभावः दृष्टः तर्हि तद्विषयकशाब्दबोधं प्रति तद्विषयकपदार्थोपस्थितिः कारणं। शाब्दबोधे तु यथा पदार्थानां भानमस्ति एवमेव तत्संसर्गस्यापि भानं वर्तते, तर्हि संसर्गविषयकशाब्दबोधः वर्तते। अयं शाब्दबोधः संसर्गविषयकोऽपि, तर्हि संसर्गांशेऽपि शक्तिः अपेक्षते। संसर्गे तु केनापि शक्तिः नोक्ता, त्रिशक्त्यभावे संसर्गस्य कथं शाब्दबोधे भानम्। अतः संसर्गस्य शाब्दबोधे भानरक्षणार्थम् एतैः अन्वितघटे शक्तिः, अन्वितः संसर्गविशिष्टः घटः घटपदेन बुध्यते इति उच्यते। तर्हि शक्त्या तस्य उपस्थितिः जाता इति कारणात् संसर्गांशेऽपि अयं कार्यकारणभावः रक्षितः भवति इति उच्यते। अस्य खण्डनं तु एवं क्रियते, पश्यतु शाब्दबोधं प्रति पदार्थोपस्थितेः कारणत्वम् इति तु सामान्यतः कार्यकारणभावः नास्ति। पदार्थोपस्थितिः प्रत्यक्षात्मिकापि भवति, शाब्दबोधः न जायते, तस्मादवश्यं वृत्तिज्ञानाधीनत्वं वक्तव्यमेव। वृत्तिज्ञानेन या पदार्थोपस्थितिः जाता तया शाब्दबोधः भवति इति वक्तव्यम्। वृत्तित्वञ्च अनुगतं नास्ति, शक्तिलक्षणा अन्यतरत्वरूपमस्ति, तर्हि अनुगमाभावात् कार्यकारणभावद्वयं वक्तव्यम्। किं वक्तव्यं? शक्तिज्ञानाधीनपदजन्यपदार्थोपस्थितिः शाब्दबोधे कारणं, लक्षणाज्ञानाधीनपदजन्यपदार्थोपस्थितिः शाब्दबोधे कारणम् इति वक्तव्यं। तर्हि शाब्दबोधं प्रति द्विविध पदार्थोपस्थित्योः कारणत्वम् आगतं। शक्तिज्ञानजन्यपदार्थोपस्थितेः लक्षणाज्ञानजन्यपदार्थोपस्थितेश्च परस्परं व्यभिचारः। यत्र एक शक्तिज्ञानेन पदार्थोपस्थितिः जाता सा लक्षणाग्रहेण न जाता, तथापि शाब्दबोधः उत्पन्नः, एवं विपरीतं। तर्हि एतद्व्यभिचारवारणार्थं किं कर्तव्यं? कार्यतावच्छेदकस्यापि परिष्कारः कर्तव्यः। शक्तिज्ञानाधीन पदार्थोपस्थिति विशिष्ट शाब्दबोधं प्रति शक्तिज्ञानाधीन पदार्थोपस्थितेः कारणता, लक्षणाज्ञानाधीन पदार्थोपस्थिति विशिष्ट शाब्दबोधं प्रति लक्षणाज्ञानाधीन पदार्थोपस्थितेः कारणता। एवं यदा कार्यतावच्छेदकानां परिष्कारः कृतः तदा संसर्गविषयकशाब्दबोधः कुत्रापि कार्यत्वेन न स्वीकृतः। यदा कार्यकारणभावद्वयं जातं तदा संसर्गविषयता कुत्रापि कार्यतावच्छेदककुक्षौ न प्रविष्टा अस्ति। तर्हि कस्य कार्यकारणभावस्य व्यभिचारः? न कस्यापि। कस्मिन्नपि कार्यकारणभावे व्यभिचारः नास्ति चेत् किमर्थं संसर्गांशे शक्तिः वक्तव्या? शक्तिः नैव वक्तव्या। भवता किम् उक्तम् आदौ? अयं कार्यकारणभावः अस्ति, अस्मिन् कार्यकारणभावे व्यभिचारः जातः इति कारणात् संसर्गांशे शक्तिः वक्तव्या। सः कार्यकारणभावः एव नास्ति, कार्यकारणभावस्तु परिष्कृतः यदा भवति तदा कस्य कार्यतावच्छेदकस्य संसर्गविषयकशाब्दबोधे स्थितिः अस्ति इति वक्तव्यं। संसर्गविषयकशाब्दबोधे वृत्तिज्ञान शक्तिज्ञानाधीन पदजन्य पदार्थोपस्थिति विशिष्ट शाब्दबुद्धित्वमस्ति वा? नास्ति। लक्षणाज्ञानाधीन पदजन्य पदार्थोपस्थिति विशिष्ट शाब्दबुद्धित्वमस्ति वा? नास्ति।
कारणाभावे कार्योत्पत्तिश्चेत् व्यभिचारः प्रकृतेः कार्योत्पत्तिरेव नास्ति चेत् व्यभिचारः एव न भवति तस्मात् संसर्गांशे शक्तिः न स्वीकर्तव्या तस्मात् अन्वितघटे शक्तिः इत्यपि पक्षः न साधुः तस्मात् केवलं घटे एव शक्तिः वक्तव्या तर्हि अन्वयस्य शाब्दबोधे भानं कथं तदन्यया रीत्या वदामः तस्य अत्र सम्बन्धो नास्ति तद् आकाङ्क्षादिवशात् भवति समभिव्याहारलभ्यः संसर्गः इति उच्यते सा अन्या कथा तस्य प्रकृते निवेशः नास्ति यः कार्यकारणभावः अस्माभिः परिष्कृतः अस्ति तदाक्रान्तता संसर्गविषयकशाब्दबोधस्य नास्ति तस्मात् यं व्यभिचारमादाय अन्विते घटे शक्तिः इति पक्षः प्रवृत्तः सः व्यभिचारः अन्यथा वारितः इति कारणात् अन्वितघटेपि पदानां शक्तिः न स्वीकर्तव्या तस्मात् कार्यान्विते शक्तिः इत्यपि पक्षः न युज्यते अन्विते शक्तिः इत्यपि पक्षः न युज्यते इति तदेव उक्तं तथा च व्यभिचारात् न कार्यान्विते शक्तिः इति अत्र उक्तं तर्हि तत्र एकः क्षुद्रोपद्रवः तं पश्य इति अध्याहारः कर्तुं शक्यते खलु तत्र इति चैत्रपुत्रस्ते जातः इत्यादौ तं पश्य इति कार्यम् अत्र अध्याहर्तुं शक्यते तर्हि इदमपि कार्यवाक्यमेव जातम् इत्युक्तौ एवम् अध्याहारे प्रमाणम् अपेक्षते इदमेव अध्याहर्तव्यम् अन्यद् न अध्याहर्तव्यम् इत्यत्र प्रमाणं किञ्चित् अपेक्षते तत्र प्रमाणं किमपि नास्ति नियमेन अध्याहारः भवति इत्यत्र प्रमाणं नास्ति किञ्च चैत्रपुत्रस्ते जातः मृतश्च इत्यादौ अध्याहारोऽपि कर्तुं न शक्यते मृतः पुत्रः द्रष्टुं शक्यते वा न द्रष्टुं शक्यते यः अध्याहारः तैः उक्तः तं पश्य इति अयम् अध्याहारः सर्वत्र न सम्भवति तस्मात् एतादृश अध्याहारविशेषे प्रमाणाभावात् सिद्धवाक्येनैव शाब्दबोधः जातः इति स्वीकर्तव्यं सिद्धवाक्येन शाब्दबोधः जातश्चेत् कार्यताविषयकः एव शाब्दबोधः इति नियमः अपगतः कार्यताविषयकः एव शाब्दबोधः इति नियमस्य अपगमे पदानां कार्यान्विते एव शक्तिः इति नियमोऽपि अपगतः तस्मात् पदानां न तत्र शक्तिः इति अत्र अवान्तरः कश्चन पूर्वपक्षः व्यवहारादिना यदा शक्तिग्रहः निरूपितः कोशाद् आप्तवाक्याद् व्यवहाराच्च तत्र त्रिषु अपि अयं पूर्वपक्षः आगतः तस्य खण्डनम् एवं कृतं तदग्रे वाक्यशेषादपि शक्तिग्रहः इत्यत्र उदाहरणत्वेन यदुक्तमस्ति किं यवमयश्चरुर्भवति इति वाक्यमस्ति यवशब्दस्य कुत्र शक्तिः इति प्रश्ने द्वेधापि उपलब्धिः अस्ति दीर्घशूकविशिष्टे आर्याणां प्रयोगः अस्ति एवं म्लेच्छानां तु कङ्गौ धान्यविशेषे वर्तते तर्हि अत्र कः शक्तिग्रहः स्वीकर्तव्यः इति प्रश्ने अयं वाक्यशेषः शक्तिनिर्णायकः भवति संदेहे जाते अत्र शक्तिः वा तत्र शक्तिः वा इति संदेहे जाते शक्तिनिर्णायकः अयं वाक्यशेषः भवति इति कारणात् शक्तिग्राहकत्वेन शक्तिनिश्चायकत्वेन अस्य गणना कृता कः अस्ति अथान्या औषधयो म्लायन्ते अधैते मोदमानास्तिष्ठन्ति वसन्ते सर्वसस्यानां जायते पत्रशातनं मोदमानाश्च तिष्ठन्ति यवाः कणिशशालिनः अयं यः अन्तिमभागः अस्ति कणिशशालिनः इति अयं दीर्घशूकविशिष्टे एव शक्तिः इति निर्णायकः भवति पूर्वं न ज्ञातम् इति नास्ति पूर्वं ज्ञातं परन्तु द्वेधा गृहीतम् इति कारणात् सन्देहः जातः सन्देहे जाते निर्णयः एतेन वाक्यशेषेण क्रियते अतः अयं शक्तिनिर्णायकः वाक्यशेषः इति वाक्यशेषात् दीर्घशूके शक्तिः निर्णीयते कङ्गौ तु शक्तिभ्रमात् प्रयोगः इति तर्हि कङ्गौ यः प्रयोगः तस्य का गतिः शक्तिः यदि अत्रैव दीर्घशूकविशेषे एव अस्ति तर्हि कङ्गौ कथं प्रयोगः इत्युक्तौ सः प्रयोगः शक्तिभ्रमात् भवति शक्तिभ्रमात् प्रयोगः भवति अत एव अस्माभिः यदा सामग्री दृष्टा तत्र सर्वत्रापि ज्ञानमेव कारणत्वेन प्रविष्टमस्ति खलु कुत्रापि वास्तविकः पदार्थः न प्रविष्टः इति उक्तं चिन्तनं कृतं खलु सामग्री यदा सर्वापि चिन्तिता तत्र सर्वत्रापि ज्ञानत्वेन प्रवेशः किमर्थं तस्य उदाहरणम् इदमस्ति शक्तिभ्रमादपि प्रयोगः भवति शक्तिभ्रमाद् वाक्यप्रयोगः भवति शक्तिभ्रमात् शाब्दबोधोऽपि भवति तस्मात् शाब्दबोधः इति कार्यं पुरुषतन्त्रम् अस्ति वस्तुतन्त्रं नास्ति अतः सर्वत्रापि ज्ञानस्य एव प्रवेशः अस्ति इति नानाशक्तिकल्पने गौरवात् इति उभयत्रापि शक्तिस्वीकारे गौरवम् एकस्य पदस्य उभयत्र शक्तिस्वीकारे गौरवम् तर्हि नानार्थकपदस्थले का गतिः तत्र किमर्थं स्वीकृतम् इत्युक्तौ तत्र उभयत्रापि प्रयोगः मुख्यः अस्ति प्रामाणिकानां प्रयोगः अस्ति इति कारणात् तत्र स्वीकृतं किञ्च किमस्ति एकत्र मुख्यः अन्यत्र लाक्षणिकः इति वक्तव्यं चेत् तत्र नियामकमपि अपेक्षते हरिपदस्य
किं देवविशेषे प्रयोगः मुख्यः, प्राणिविशेषे गौणः लाक्षणिकः, अथवा प्राणिविशेषे मुख्यः, देवविशेषे गौणः लाक्षणिकः इत्यत्र नियामकं किञ्चित् अपेक्षितं। तद् नियामकं किमपि नास्ति। तन्नियामकाभावात् अगत्य उभयत्रापि शक्तिः स्वीकर्तव्या भवति। भो तात्पर्यं गृहीतं चेदपि अयं शक्यो वा लक्ष्यो वा इति निर्णायकम् अपेक्षते खलु। शब्देन विवक्षितः अयमस्ति। देवः वा प्राणिः वा अथवा अन्यः मनुष्यः कश्चन विवक्षितः अस्ति इति विशेषणैः अथवा किं समभिव्याहारात् ज्ञातुं शक्यते। सः शक्यो वा लक्ष्यो वा इति निर्धारणं कथम्? उभयथापि प्रयोगः अस्ति। तथा तो न भवति खलु। तथा तो न भवति खलु। तर्हि सा यदि स्वीक्रियते चेत् अन्यस्मिन् प्रयोगे तत्र वक्तुः इच्छा अस्ति, सापि निर्णायिका। अत एव नानाशक्तिकत्वं सिद्ध्यति। तदेव उच्यते। अवश्यं ज्ञातुं शक्यते भो, तत्र विवादो नास्ति। किमस्ति? एकं पदं नानाशक्तयः तासु शक्तिषु का शक्तिः प्रकृते कार्यं करोति इति निर्णयः प्रकरणादिना क्रियते। अत्र शक्तिः अस्ति लक्षणा नास्ति इति निर्णयः तेन कर्तुं शक्यते वा? तन्न कर्तुं शक्यते इति उच्यते। एव सत्यम्। एवम् एवम् इष्यते इष्यते, क्लेशः नास्ति। परन्तु किं वक्तव्यम्? अत्रत्यः एव प्रयोगः मुख्यः, अत्रत्यः गौणः इत्यत्र नियामकं किं? किमपि नास्ति। प्रकरणम् उभयथापि अस्ति। एवं तस्मात् अत एव किम् उक्तं? शक्तिः का कार्यं करोति इत्यत्र तन्नियामकं भवति। एवं परन्तु अत्र शक्तिः अस्ति, अत्र शक्तिः नास्ति इति न साधयति तत्। एवं एवं उभयोः अपि प्रयोगयोः मुख्यत्वमेव, तत्र गौणत्वे नियामकं नास्ति। अत एव नियामकाभावात् उभयत्रापि प्रयोगस्य मुख्यत्वात् उभयत्रापि शक्तिः स्वीक्रियते। हर्यादिपदे तु विनिगमकाभावात् नानाशक्तिकल्पनम् इदमेव विनिगमकाभावादित्यनेन उक्तम्। अस्य प्रयोगस्य मुख्यत्वम् अस्य गौणत्वम् इत्यत्र विनिगमकं किमपि नास्ति। तस्मात् तत्र नानाशक्तिकल्पनम् इति। अत्र तु पश्यतु, कुत्र यवशब्दे तु विनिगमकम् अस्ति, वाक्यशेषः विनिगमकः अस्ति, वाक्यशेषः तस्मिन् वर्तते इति किञ्चित् प्रमाणं लब्धं। वाक्यशेषः अत्र यवपदस्य प्रयोगः कर्तव्यः इति वदति। किञ्चित् वा प्रमाणं तत्र लब्धं, तथा प्रमाणं किञ्चित् अपेक्षितं। तत् तादृशप्रमाणस्य असत्वात् नानार्थकत्वम् इति उच्यते। एवं विवरणापि शक्तिग्रहः वर्णनं तु तत्समानार्थपदान्तरेण तदर्थकथनम् इदम् अस्माभिः पूर्वमेव दृष्टम्। आख्यातस्य विषये उच्यते। यथा घटः अस्ति इत्यस्य कलशोऽस्ति इत्यनेन विवरणात् घटपदस्य कलशे शक्तिग्रहः एवं पचति इत्यस्य पाकं करोति इत्यनेन विवरणात् आख्यातस्य यत्नार्थकत्वं कल्प्यते। एवं प्रसिद्धपदस्य सान्निध्यादपि शक्तिग्रहः भवति। यथा इह सहकारतरौ मधुरं पिकौरौति इत्यादौ पिकशब्दस्य कौकिले शक्तिग्रहः प्रसिद्धः इति। तत्र तर्हि एतावता शक्तिग्राहकाणि सर्वाण्यपि प्रमाणानि उक्तानि। शक्तिः का इत्यपि निर्णयः कृतः, शक्तिग्राहकाणि प्रमाणानि कानि इत्यपि निरूपितम्। इतः परम् इयं शक्तिः कुत्र वर्तते इति निर्णयः क्रियते। एवं शक्तेः स्वरूपं तद्ग्राहकं च निश्चितम्। इतः परं सा कुत्र अस्ति इति वक्तव्यम्। अन्तिमे गत्वा शक्तं पदम् इति एकेन शब्देन अस्य निरूपकं किम् इति उच्यते। एवं शक्तिः पदस्य अर्थस्य च सम्बन्धः इति आरब्धम्। तत्र एकः सम्बन्धी भवति शक्यः, अन्यः सम्बन्धी भवति शक्तः इति। तर्हि एकः सम्बन्धी कः इति इदानीं निरूपणं क्रियते। शक्यः कः इति निरूपणार्थम् इतः परं पूर्वपक्षः सिद्धान्तश्च। तत्र पूर्वपक्षः प्रायः बहुभिः श्रुतः अस्ति, प्रसिद्धः अस्ति। जातौ एव शक्तिः किमर्थम् इत्यपि प्रसिद्धम् अस्ति। तस्मात् तद्विषये बहु किमपि न वक्तव्यमस्ति। तथापि किञ्चित् स्पृष्ट्वा यथा पङ्क्त्यर्थः भवति तथा किञ्चित् उक्त्वा अग्रे गच्छामः। एवं तत्र जातौ एव शक्तिग्रहः। यदा एवं शक्तेः निरूपणं कृतं तदुत्तरम् इयं या शक्तिः अस्ति सा शक्तिः जाता एव अस्ति, न तु व्यक्तौ व्यभिचारात् अनन्त्याच्च।
व्यभिचारात् इत्यस्य अर्थः व्यक्तौ यदि शक्तिः स्यात् तर्हि यस्यां व्यक्तौ शक्तिः गृहीता शाब्दबोधे तस्याः एव भानम् अपेक्षितं स्यात् एवं निर्बन्धो नास्ति। एकस्यां व्यक्तौ शक्तिः गृहीता अन्यस्यां न गृहीता सा शाब्दबोधे भासते, तर्हि यस्यां व्यक्तौ शक्तिः न गृहीता सापि शाब्दबोधे भासते इति कारणात् व्यभिचारः। गोशब्दस्य एकस्यां गवि शक्तिः गृहीता, गावः इति बहुवचनान्तः प्रयोगः कृतः, श्रुत्वा बहूनां गवाम् उपस्थितिः भवति, तर्हि अन्यासां पूर्वं शक्तिग्रहे विषयत्वम् अस्ति वा? नास्ति। शक्तिग्रहस्तु एकस्यां व्यक्तौ एव जातः, अन्यस्यां व्यक्तौ न जातः, सा व्यक्तिः शाब्दबोधे विषयः अस्ति। तस्मात् शक्तिग्रह अविषयत्वेपि शाब्दबोधविषयत्वात् व्यभिचारः, शक्त्यभावेपि शाब्दबोधविषयत्वम् आगतम् इति अयं व्यभिचारः। तस्मात् सर्वासु व्यक्तिषु शक्तिः वक्तव्या, एकस्यां व्यक्तौ शक्तिः इति वक्तुं न शक्यते। सर्वासु व्यक्तिषु शक्तिः उच्यते चेत् व्यक्तिभेदेन शक्तिभेदः व्यक्तीनाम् आनन्त्यात् शक्तेः आनन्त्यात् तदग्रे उच्यते। व्यभिचारात् आनन्त्याच्च इत्यनेन यदा सर्वासु व्यक्तिषु शक्तिः स्वीक्रियते तदा व्यक्तिभेदात् शक्तिभेदः व्यक्तीनाम् आनन्त्यात् शक्तेः आनन्त्यम् इति। किञ्च एतावता किं कृतं? व्यक्तिशक्तिपक्षे दूषणम् उक्तम्। तर्हि जातौ शक्तिः स्वीकर्तव्या वा? व्यक्तिशक्तिपक्षे दूषणं जातं चेत् शक्तिपक्षः सिद्ध्यति वा इति प्रश्ने स्वपक्षेपि युक्तिः अस्ति इति वदति। कथं? जातिं विना किं व्यक्तिं विना, इदानीं प्रश्नः मध्ये एवं कर्तव्यः भवति, किञ्चित् व्यक्तिं विना जातिभानस्य असम्भवात् व्यक्तेरपि भानम् इति केचित् इति अस्ति। तर्हि प्रश्नः एवं भवति, व्यक्तौ शक्तिः न स्वीक्रियते, जातौ एव शक्तिः स्वीक्रियते, भवता व्यक्तौ शक्तिः नास्ति इति उच्यते। तर्हि व्यक्तिं विना जातेः भानं कदाचिदपि न भवति खलु? एवं व्यक्तिं विना जातेः भानं न सम्भवति। तो जातौ शक्तिः अपेक्षते चेत् व्यक्तौ अपि सा भवेदेव खलु इति प्रश्ने तत्र उच्यते। तथा न, जातौ या शक्तिः अस्ति सा शक्तिरेव व्यक्तेः अपि भानं प्रयोजयति। अग्रे क्रमेण तद्विषये आगच्छति। यदा कार्यकारणभावं पश्यामः तदा जातिशक्तिवादिना एवमेव कार्यकारणभावः उच्यते। जातिविषयकः शक्तिग्रहः जातिप्रकारकव्यक्तिविशेष्यकशाब्दबोधं प्रति कारणम्, एवमेव कार्यकारणभावः स्वीक्रियते। जातिविषयकः शक्तिग्रहः जातिप्रकारकव्यक्तिविशेष्यकशाब्दबोधं प्रति कारणम्। तर्हि जातौ यः शक्तिग्रहः अयमेव व्यक्तेः अपि भानं प्रयोजयति चेत् व्यक्तिभानार्थं पृथक् शक्तेः आवश्यकता नास्ति इति तेषां पक्षे कार्यकारणभावः क्रमेण अग्रे आगच्छति। तदनुसारेण अग्रे गच्छामः। एवं तन्न शक्तिं विना व्यक्तिभान अनुपपत्तेः कार्यकारणभावः अस्ति। शाब्दबोधे भानमपेक्षते चेत् शक्तिः वा लक्षणा वा तत्र अपेक्षते एव खलु। वृत्त्या यः पदार्थः उपस्थितः स एव शाब्दबोधे भासते। जातिशक्तिः या भवता उक्ता अस्ति तत्र शक्तिग्रहे व्यक्तेः भानं नास्ति। शक्तिग्रहे यदि व्यक्तेः भानं नास्ति चेत् उपस्थितौ अपि व्यक्तिः न भासते। त्रिशक्तिज्ञानाधीना उपस्थितिः व्यक्तेः नास्ति चेत् शाब्दबोधे भानं कथम् इति प्रश्नः अयं तदवस्थः एव। तदेव उच्यते शक्तिं विना व्यक्तिभान अनुपपत्तेः। तदा उच्यते शक्तिः एव स्वीकर्तव्या इति निर्बन्धः अस्ति वा? शाब्दबोधे भानार्थं निर्बन्धो नास्ति। लक्षणां स्वीकुर्मः। गामानय इति वाक्यमस्ति। गोशब्दस्य गोत्वम् इत्यर्थः। गोत्वे आनयनकर्मत्वं बाधितम्, अन्वयानुपपत्तिः वर्तते। तस्मात् लक्षणा स्वीकर्तव्या। लक्षणया व्यक्तेः भानम्, उपस्थितिः जाता, व्यक्तिः शाब्दबोधे भासते, बाधकं किमपि नास्ति खलु। तदा उच्यते अनुपपत्तिप्रतिसन्धानं विनापि व्यक्तिबोधात्। यत्र अनुपपत्तिः वर्तते तत्र एवं प्रकारः कथञ्चित् समर्थयितुं शक्यते। यत्र अनुपपत्तिः नास्ति तत्र का गतिः? गौः अस्ति इत्यादि वाक्येषु सत्ता गोत्वे न बाधिता। तर्हि एतादृशस्थलेषु व्यक्तिबोधस्तु अनुभवसिद्धः अस्ति चेत् लक्षणया इति वक्तुं न शक्यते। लक्षणा बीजस्य प्रकृते असत्त्वात् इति। तर्हि तदुपरि प्रश्नः भवति, अस्तु जातौ शक्तिः मास्तु इति उक्तं भवता, व्यक्तौ शक्तिः स्वीकृता, तर्हि व्यक्तिशक्तिपक्षे आनन्त्यं वर्तते एव। दोषद्वयं यत् पूर्वोक्तं तत्तु न वारितमस्ति खलु एतावता। व्यभिचारो वा आनन्त्यं वा इति उभयथापि यद् दूषणं कृतं तस्य वारणं तु न कृतमस्ति। तदा उच्यते न
सर्वासु व्यक्तिषु एकैव शक्तिः स्वीक्रियते। सर्वासु व्यक्तिषु एकैव शक्तिः यस्मात् स्वीक्रियते तस्मात् आनन्त्यं नास्ति। व्यक्तिभेदेपि शक्तिभेदो नास्ति, आनन्त्यप्रयुक्तः दोषो नास्ति। सर्वासु व्यक्तिषु शक्तिः स्वीक्रियते इति कारणात् व्यभिचारोऽपि नास्ति। या व्यक्तिः शाब्दबोधे भासते सा सर्वान्तर्गता वर्तते। सर्वान्तर्गतत्वात् तत्रापि पूर्वं शक्तिः गृहीता, गृहीतशक्तिका व्यक्तिः एव शाब्दबोधे भासते इति कारणात् व्यभिचारोऽपि नास्ति। तर्हि दोषद्वयमपि एतेन वादितं भवति। तर्हि प्रश्नः एवं भवति, सर्वासु व्यक्तिषु शक्तिः स्वीक्रियते चेत् एतावता अनुगमः न जातः खलु। यतः किमस्ति, शक्तिग्रहस्य शाब्दबोधं प्रति यदा कारणत्वं वक्तव्यं तदा कार्यकारणभावः कथं भवति? तद्विषयकशाब्दबोधं प्रति तद्विषयकशक्तिग्रहः कारणं, तद्विषयकशाब्दबोधं प्रति तद्विषयकशक्तिग्रहः कारणम्। इदानीं शक्तिग्रहस्तु अनन्तासु व्यक्तिषु वर्तते। तर्हि शक्तिग्रहे किं सर्वासां भानं वक्तव्यं। तर्हि अनन्ताः व्यक्तयः शक्तिग्रहे विषयीभूताः इति वक्तव्यं। तर्हि यदा ज्ञानस्य कारणता तदा विषयतानां कारणतावच्छेदकत्वं। विषयताः कारणतावच्छेदिकाः भवन्ति। तर्हि अनन्तव्यक्तिविषयकत्वं यस्मात् कारणीभूतज्ञानस्य वर्तते तस्मात् तत्तद्व्यक्तिविषयतायाः कारणतावच्छेदकत्वं वक्तव्यं। तादृशविषयतानाम् आनन्त्यात् कार्यकारणभावभेदः भवेदेव खलु। तदुक्तं न च अननुगमः इत्यनेन। तदा उच्यते न व्यक्तिविषयकशक्तिग्रहत्वेन कार्यकारणभावः नोच्यते, अपितु जात्यवच्छिन्नविषयकशक्तिग्रहत्वेनैव कार्यकारणभावः। गोत्वावच्छिन्नविषयकशाब्दबोधं प्रति गोत्वावच्छिन्नविषयकशक्तिग्रहत्वेन कारणता। गोत्वावच्छिन्ना विषयता सकलासु व्यक्तिषु एकैव अस्ति इति कारणात् अननुगमः नास्ति, आनन्त्यमपि नास्ति। कारणतावच्छेदकत्वं गोत्वावच्छिन्नविषयतायाः एव। सर्वासु व्यक्तिषु अनुगतं यद् गोत्वम् अस्ति, अनुगता या विषयता अस्ति, सा विषयता कारणतावच्छेदकत्वेन स्वीक्रियते। सा च एका अस्ति इति कारणात् अननुगमप्रयुक्तोऽपि दोषः नास्ति, आनन्त्यप्रयुक्तोऽपि दोषः नास्ति इति उच्यते। एतावता अस्माभिः तेन यः कार्यकारणभावः उक्तः तस्य वारणं तु न कृतं। जातिविषयकशक्तिग्रहेणैव व्यक्तेः अपि भानं सम्भवति खलु, तस्य तु वारणं न कृतमस्ति खलु। सः कार्यकारणभावः नैव वारितः। स्वपक्षे कथञ्चित् दोषाणां वारणं कृतम्। एवं कार्यकारणभावः अस्ति, अनुगमोऽपि अस्ति, आनन्द्यमपि नास्ति इति उक्तं। परन्तु तेन या रीतिः उक्ता सा तु न खण्डिता अस्ति। जातिशक्तिग्रहः एव जातिविशिष्टव्यक्तिभानप्रयोजकः इति या तस्य रीतिः अस्ति तस्याः खण्डनं न कृतं। तस्याः खण्डनम् इतः परं क्रियते। जातिविषयकः शक्तिग्रहः इति खलु उच्यते भवता, तस्य आकारः वक्तव्यः। किं गोत्वं गोपदशक्यम् इति शक्तिग्रहस्य आकारो वा, अथवा गौः किं गौः शक्या इति वा शक्तिग्रहस्य आकारः इति। कथम् आकारः इति इतः परं तस्य विकल्पं कृत्वा खण्डनं करोतु। यदि एवम् आकारः तर्हि सिद्धिः, यदि एवम् आकारः तथापि अस्मत्पक्षसिद्धिरेव इति वक्तव्यमस्ति। तदर्थम् इतः परं ग्रन्थः। किञ्च गौः शक्या इति शक्तिग्रहः यदि तदा व्यक्तौ शक्तिः। पश्यतु, शक्तिग्रहः प्रसिद्धः कः अस्ति? यस्माद् व्यक्तेः शाब्दबोधे भानं भवति तर्हि व्यक्तिधर्मिकः शक्तिग्रहः इति सुरसतया आगच्छति। स्वारस्यं तत्रैव अस्ति। व्यक्तेः शाब्दबोधे भानं भवति चेत् शक्तिग्रहेपि व्यक्तिः एव भासते। तर्हि गौः शक्या इति शक्तिग्रहस्य आकारः। एवं क्लेशः कः अस्ति प्राभाकरस्य? तेन अयमेव शक्तिग्रहः इति वक्तुं न शक्यते। यतः प्राभाकरमते भ्रमात्मकं ज्ञानं किमपि नास्ति। एवं भ्रमात्मकं ज्ञानं नास्ति इति कारणात् वस्तुतः शक्तिः गोत्वे वर्तते, परन्तु गवि भासते अयं भ्रमः इति तेन वक्तुं न शक्यते। सर्वमपि ज्ञानं परमात्मकमेव। तस्मात् गौः शक्या इति यदि शक्तिग्रहः तर्हि प्रमा विषयसाधिका, तर्हि व्यक्तौ शक्तिः सिद्धा। तस्मात् तेन किं वक्तव्यं? न एवं शक्तिग्रहः न भवति, गोत्वं गोपदशक्यम् इत्येव शक्तिग्रहः भवति इति वक्तव्यम्। एवं यदा तु गोत्वं गोपदशक्यम् इति शक्तिग्रहः तदा अस्माकम् अवसरः लभ्यते। कथम् अवसरः लभ्यते तदुच्यते। पश्यतु, यदि तु गोत्वं शक्यम् इति शक्तिग्रहः तदा गोत्वप्रकारकपदार्थस्मरणं शाब्दबोधश्च न स्यात्।
समानप्रकारकत्वेन शक्तिज्ञानस्य पदार्थस्मरणं शाब्दबोधं प्रति च हेतुत्वात् इति। किं जातं गोत्वं गोपदशक्यम् इति शक्तिग्रहः गोत्वविशेष्यकः अस्ति। अस्मिन् शक्तिग्रहे गोत्वं विशेष्यविधया भासते चेत् शक्तिग्रहजन्यपदार्थोपस्थितौ तस्य प्रकारविधया भानं कथम्? पदार्थोपस्थितिः व्यक्तेः भवति खलु। गोत्वप्रकारिका गोविशेषिका पदार्थोपस्थितिः शाब्दबोधोऽपि तादृशः एव। शाब्दबोधे यः प्रकारः पदार्थोपस्थितौ यः प्रकारः स एव शक्तिग्रहे प्रकारः अपेक्षते, स एव विशेष्यः अपेक्षते। यः तत्र विशेष्यः सः अत्र विशेष्यः। समानविषयकत्वेन तयोः कार्यकारणभावः अस्ति। तद्विषयकशाब्दबोधं प्रति तद्विषयक उपस्थितेः कारणता तद्विषयक उपस्थितौ तद्विषयकशक्तिग्रहस्य कारणता इत्यस्य कः अर्थः? एवमेव अर्थः। तद्धर्मावच्छिन्न तद्विशेष्यकशाब्दबोधं प्रति तद्धर्मप्रकारक तद्धर्मी विषयकशाब्दबोधं प्रति तद्धर्मप्रकारक तद्धर्मी विषयकपदार्थोपस्थितेः कारणता तद्धर्मप्रकारक तद्धर्मी विशेष्यकोपस्थितिं प्रति तद्धर्मप्रकारक तद्धर्मी विशेष्यक शक्तिग्रहस्य कारणता इति वक्तव्यं। भवतां शक्तिग्रहः गोत्वधर्मिकः अस्ति, तर्हि उपस्थितौ वा शाब्दबोधे वा गोत्वं प्रकारः कथम्? इदं वर्णयितुं न शक्यते इति। किञ्च दूषणान्तरमपि अस्ति। भवतां मते सर्वं ज्ञानं परमात्मकं खलु, तर्हि गोत्वं शक्यम् इति शक्तिग्रहः गोत्वे शक्तिं साधयति। गोत्वे शक्तिः सिद्धा चेत् शक्यतावच्छेदकं जातं गोत्वत्वम्। एवं शक्यतावच्छेदकं जातं गोत्वत्वं। गोत्वत्वं च निखिलगोसमवेतत्वे सति गवेतरासमवेतत्वरूपं। तर्हि किं साधितं भवता? किमपि न साधितम्। अननुगमवारणार्थम् आनन्त्यवारणार्थं खलु जातौ शक्तिः उक्ता। जातौ या शक्तिः वर्तते शक्यतावच्छेदकमुक्षौ भवतां मध्ये जगत् प्रविष्टं सर्वम्। अस्मन् मध्ये केवलं गावः एव प्रविष्टाः, भवतां मध्ये तु तदतिरिक्ताः पशवः सर्वेपि प्रविष्टाः इति कारणात् तवैव गौरवम् इति तत्र उच्यते। शक्यतावच्छेदकांशे तव गौरवं भवति इति। किंच गोत्वे यदि शक्तिः तदा गोत्वत्वं शक्यतावच्छेदकं वाच्यं। गोत्वत्वं तु गवेतरासमवेतत्वे सति सकलगोसमवेतत्वं तथा च गोव्यक्तीनां शक्यतावच्छेदके अनुप्रवेशात् तवैव गौरवं। शक्यतावच्छेदकांशे एतेषां प्रवेशः वर्तते इति कारणात् तवैव गौरवं वर्तते। लाघवमादाय भवान् प्रवृत्तः जातौ शक्तिं साधयितुं स्वमते एव गौरवम् आपतितम्, अतः एवं न वक्तव्यम्। तस्मात् जातौ शक्तिः न वक्तव्या, किन्तु तत्तज्जात्याकृति विशिष्ट तत्तद्व्यक्तिबोध अनुपपत्या कल्प्यमाना शक्तिः जात्याकृति विशिष्ट व्यक्तावेव विश्राम्यति। तस्मात् शाब्दबोधे भान अनुपपत्या शक्तेः कल्पना वर्तते। अयं सम्बन्धः किमर्थं कल्पितः? यस्मात् पदविशेषेण अर्थविशेषः शाब्दबोधे भासते। तर्हि शाब्दबोधे भान अनुपपत्या शक्तिकल्पना वर्तते चेत् शाब्दबोधे यः भासते शक्तिः अपि तत्रैव वक्तव्या। शाब्दबोधे जातिविशिष्टा व्यक्तिः भासते तर्हि तद्बोध अनुपपत्या कल्प्यमाना शक्तिः अपि जातिविशिष्टव्यक्तावेव वर्तते इति। तत्रापि मतभेदः अस्ति। आकृतेः अपि भानं वर्तते। जात्याकृतिव्यक्तयः पदार्थः इति सूत्रानुसारेण तु जातिः आकृतिः उभयविशिष्टव्यक्तौ एकैव शक्तिः वर्तते। नवीनपक्षस्तु जातिविशिष्टव्यक्तौ एका शक्तिः आकृतौ च अन्या शक्तिः पृथक् शक्तिः। भानं तु एकविधमेव इति सा अन्याकरः सर्वात्। तत्र अन्यः विचारः कर्तव्यः भवति। अस्तु, परन्तु प्रकृते तस्य आवश्यकता नास्ति। तात्पर्यम् एवमेव जातिविशिष्टव्यक्तावेव शक्तिः स्वीकर्तव्या इति। तर्हि शक्तिः का इति उक्तं, शक्यः कः इति उक्तम्। अवशिष्टं तृतीयं तदुक्तं शक्तं पदम् इति। शक्तिरूपः यः सम्बन्धः तस्य एकः सम्बन्धी जातः शक्यः, अपरः सम्बन्धी भवति शक्तः। तदुक्तं शक्तं पदम् इति। पदं नाम किं? शक्तं शक्तिमत् यत् तद्भवति पदम् इति। तच्चतुर्विधं क्वचिद् यौगिकं क्वचिद् रूढं क्वचिद् योगरूढं क्वचिद् यौगिकरूढम्। अयं विलक्षणः विभागः पदानां। क्वचित् क्वचित् इति यद्यपि अस्ति तथापि किञ्चित् इति तदर्थः। एकमेव पदम् अस्मिन् देशे यौगिकम् अन्यस्मिन् देशे रूढम् इति नास्ति। इदं किञ्चित् पदं यौगिकं किञ्चित् पदं रूढं, किञ्चित् पदं योगरूढं किञ्चित् पदं यौगिकरूढम् इति अस्ति। तदर्थम् इदानीं तेषाम् अर्थः कः इति उच्यते। तथा हि यत्र अवयवार्थः एव बुध्यते तद् यौगिकं, यत्र अवयवशक्त्या विशिष्टः अर्थः बुध्यते
तादृशस्थले तत्पदं विशिष्टार्थबोधकं तत्पदं यौगिकम् इति उच्यते। तस्य पदस्य संज्ञा यौगिकं पदम् इति। अत एव मया किम् उच्यते, बोध्यते इति उच्यते, तद्वाचकम् इति नोच्यते। अवयवशक्त्या यत्र विशिष्टः अर्थः बुध्यते तद्बोधजनकं पदं यौगिकं पदम् इति लोके व्यवहारः अस्ति। यथा पाचकादिपदं, वस्तुतः नैयायिकमध्ये पाचकः इति पदं न भवति, शक्तं पदम् इति यदि रीतिः तर्हि इदं वाक्यमस्ति। तथापि किमस्ति, विशिष्टः अर्थः बोधनीयश्चेत् एवम् अनुपूर्वी प्रयुज्यते। तर्हि अस्याः अनुपूर्व्याः पाचक इति पदस्य शक्तिः तत्र नास्ति, पाककर्तरि शक्तिः नास्ति, किन्तु एतद् समुदाय घटकीभूतानां प्रत्येकम् अर्थविशिष्टे शक्तिः वर्तते। तादृश अर्थविशेषवाचक अवयव समुदायत्वं नाम यौगिकत्वम् इति वक्तुं शक्यते। इदं तत्र विवक्षितम् अस्ति। अतः पाचक इति पदं यौगिकम् इत्यस्य अर्थः तादृश किं योगसम्बन्धी अथवा योगघटितं, योगः नाम तादृश स्वीय स्वस्व अर्थविशेषवाचक पदानाम् अव्यवहित पूर्वापरी भावः इति। यथा पाचक इति पदे अस्ति धातुः एवं प्रत्ययः, कृत् प्रत्ययः, एतयोः उभयोः अपि प्रत्येकम् अर्थविशेषः प्रसिद्धः। अर्थविशेषवाचक पदानां परस्परम् अव्यवहित पूर्वापरी भावः सः प्रकृते वर्तते। अतः इदं पदं यौगिकम् इति उच्यते। एवं सर्वत्र स्थितिः नास्ति, क्वचित् एवम् अवयवाः न भवन्ति, क्वचित् सर्वोपि समुदायः एव तादृश अर्थविशेषबोधकः भवति। तादृशस्थले उच्यते रूढम्। यथा शक्तं पदं, शक्तं यत् पदमस्ति गोपदं घटपदम् इत्यादिकम्, इदं सर्वमपि रूढम्। तस्य पदस्य या आनुपूर्वी अस्ति सा आनुपूर्वी एव शक्ततावच्छेदिका भवति। तेन रूपेणैव तस्य अर्थविशेषवाचकत्वं तद्भवति रूढं। तदेव अत्र उदाहरणत्वेन उच्यते। तथा हि अत्र अवयवार्थः एव बुध्यते यस् तद् यौगिकं, यथा पाचकादिपदं यत्र अवयवशक्तिनिरपेक्षया समुदायशक्त्या गृह्यते तद् रूढं, यथा गोमण्डपादिपदम् इति। यत्र तु अवयवशक्तिविशेषे समुदायशक्तिरपि अस्ति तद् योगरूढम् इति। यस्मिन् अर्थे अवयवशक्तिः वर्तते, अवयवानां यादृश विशिष्ट अर्थवाचकत्वं स एव अर्थः, तेन रूपेण इति न, रूपान्तरेण स एव अर्थः यत्र बुध्यते तस्य समुदायस्य योगरूढम् इति संज्ञा। एवं तस्य समुदायस्य योगरूढं, यतः पदम् इत्युक्तौ प्रकृते पदशब्देन किम् आनुपूर्वी विशेष विशिष्ट वर्णसमुदायः एव विवक्षितः अस्ति। अयं वर्णसमुदायः तादृश अवयवघटितोऽपि अस्ति, स्वतन्त्रम् अर्थविशेषवाचकोऽपि वर्तते, धर्मान्तरावच्छिन्न तदर्थवाचकोऽपि वर्तते। अतः अयं जातः योगरूढः। इदं पदं जातं योगरूढं। यथा पङ्कजपदं, पङ्कजपदस्य पङ्कजनिकर्तरि शक्तिः वर्तते। अवयवात् यदा बोधः भवति, अवयवात् यदा पदार्थविशेषाणां बोधः भवति, सः पङ्कजनिकर्तृत्वेन रूपेणैव भवति। यतः अवयवशक्तिः कुत्र अस्ति, पङ्कजनिकर्तरि। अवयवाः प्रत्येकम् अर्थोपस्थापकाः वर्तन्ते, तर्हि प्रत्येकं येन येन रूपेण अर्थाः उपस्थिताः तेन तेन रूपेणैव तेषां शाब्दबोधे भानमस्ति। तस्मात् पङ्कजशब्दात् अवयवशक्त्या पङ्कजनिकर्ता अयम् उपस्थितः भवति, अयं बुध्यते। समुदायशक्तिः परं कुत्र अस्ति, पद्मत्वावच्छिन्ने। तर्हि अयं यः समुदायः अस्ति पङ्कज इति, एतत् समुदायावच्छिन्ना अन्या एका शक्तिः वर्तते। सा शक्तिः कस्मिन् वर्तते, पद्मत्वावच्छिन्ने वर्तते। किं जातं परन्तु पङ्कजनिकर्तृत्वम् एवं पद्मत्वम् उभयमपि एकस्मिन्नेव धर्मिणि वर्तते। तस्मात् धर्मी एकः वर्तते, रूपं परं भिन्नमस्ति। एवं धर्मी एकः, रूपं परं भिन्नम्। अत एव किम् उक्तं तेन, पश्यतु, अवयवशक्तिविशेषे विशेषे समुदायशक्तिरपि अस्ति। शक्तिविशेषे इत्युक्तौ शक्तिमति
धर्मी विशेषे समुदाय शक्ति अस्ति। रूपस्य ऐक्यं नास्ति, रूपं तु भिन्नं भिन्नं, रूपं तु भिन्नं भिन्नं। एकया शक्त्या पंकजनिकर्तृत्वेन रूपेण बोधः, अन्यया शक्त्या पद्मत्वेन रूपेण बोधः। धर्मी परमेकः इति कारणात् योगरूढं, यस्मिन् योगः तस्मिन्नेव रूढिः इति इदं योगरूढम् इति। तदेव उच्यते तथा हि पंकजपदम् अवयवशक्त्या पंकजनिकर्तृरूपम् अर्थं बोधयति, समुदायशक्त्या च पद्मत्वेन रूपेण पद्मं बोधयति इति। तर्हि अत्र उच्यते समुदायशक्त्या एतद् वर्णनं किमर्थं क्रियते इति वदामि। किमर्थं पंकजनिकर्तृत्वेनैव रूपेण बोधयति इति उच्यते, यस्मात् केवल अवयवशक्तिः अतिप्रसक्ता अस्ति। पंकजनिकर्तृत्वं केवलं पद्मस्य नास्ति, अन्येपि सन्ति बहवः पदार्थाः, ये ये पंके उत्पद्यन्ते सर्वेपि पंकजाः एव। तस्मात् पंकजनिकर्तृत्वम् अतिप्रसक्तं, पंकजनिकर्तृत्वेनैव केवलं बोधः स्यात्। तर्हि यस्य तात्पर्यं नास्ति, यस्य बोधे तात्पर्यं नास्ति, तस्यापि बोधः स्यात् अतिप्रसक्तः, विवक्षितार्थबोधो न स्यात्। तस्मात् तादृश अतिप्रसक्तस्य योगार्थस्य संकोचार्थं रूढेः आवश्यकता अस्ति। तदेव उक्तं केवलया अवयवशक्त्या कुमुदेपि प्रयोगः स्यात् इति वाच्यं रूढिज्ञानस्य केवलयौगिकार्थबुद्धौ प्रतिबन्धकत्वादिति प्राञ्चः। तर्हि किं जातम्, अतिप्रसक्तः योगः रूढ्या अस्माभिः संकोच्यते। तर्हि उच्यते योगः अतिप्रसक्तः खलु, अतिप्रसक्तः चेत् कुमुदम् उद्दिश्य पंकजः इति पदप्रयोगः किमर्थं न भवति? योगस्तु तत्र वर्तते, योगः अस्ति चेत् तद्विवक्षया कुमुदविवक्षया पंकजपदप्रयोगः किमर्थं न भवति इति प्रश्ने तत्र प्राचीनैः किम् उच्यते? प्राचीनैः प्रतिबद्धप्रतिबन्धकभावः उच्यते। इदं यत् रूढिज्ञानमस्ति, इदं रूढिज्ञानं पद्मातिरिक्ते पंकजनिकर्तृत्वप्रकारकं बोधं प्रतिबध्नाति। पद्मातिरिक्ते पंकजनिकर्तृत्वप्रकारकबोधं प्रति रूढिज्ञानं प्रतिबन्धकम्। रूढि पंकजपदं रूढं पद्मे रूढम् इति ज्ञानं प्रतिबन्धकम्। तर्हि पद्मातिरिक्ते पंकजनिकर्तृत्वप्रकारकबोधः इत्यस्यैव अर्थः उच्यते। पद्मत्व अनवच्छिन्ना या पंकजनिकर्तृत्वावच्छिन्ना प्रकारता। पद्मत्व अनवच्छिन्ना या पंकजनिकर्तृत्वावच्छिन्ना प्रकारता तादृश प्रकारताशाली शाब्दबोधं प्रति, अथवा पद्मत्व अतिरिक्त धर्मावच्छिन्न विषयता निरूपित पंकजनिकर्तृत्व प्रकारताक शाब्दबोधं प्रति। कुमुदे यदा पंकजनिकर्तृत्वं प्रकारः तदा कुमुदनिष्ठ विषयतायाः अवच्छेदकः धर्मः कुमुदत्वं, न तु पद्मत्वं। तर्हि पद्मत्व अनवच्छिन्ना विषयता कुमुदनिष्ठा विषयता, तादृश पद्मत्व अनवच्छिन्न विषयता निरूपित पंकजनिकर्तृत्व प्रकारताशाली शाब्दबोधः कुमुदं पंकजनिकर्तृ इत्याकारक शाब्दबोधः। एतादृश शाब्दबोधं प्रति पंकजपदं पद्मे रूढम् इति रूढिज्ञानं मणिमन्त्रन्यायेन प्रतिबन्धकं। प्रतिबद्धप्रतिबन्धकभावश्चेत् तत्र मुद्रा अपेक्षते इति नियमः नवीनैः कृतः। एतेषां तु सर्वेषां कथमस्ति प्राचीनमते मणिमन्त्रन्यायेन प्रतिबन्धकता। दाहं प्रति मणेः प्रतिबन्धकत्वं। मुद्रा अस्ति वा तत्र? नास्ति, मुद्रा नास्ति। मुद्रां विनापि प्रतिबन्धप्रतिबन्धकभावः अनुभवसिद्धः, सः एव अनुभवसिद्धः, स एव प्रतिबद्धप्रतिबन्धकभावः अत्र स्वीक्रियते। तर्हि एवं प्रतिबद्धप्रतिबन्धकभावं कल्पयित्वा पद्मातिरिक्ते पंकजपदस्य प्रयोगं प्राचीनाः वारयन्ति। नवीनास्तु किं वदन्ति? आवश्यकता नास्ति, कुमुदे प्रसक्तिरेव नास्ति, प्रसक्तं चेत् वारणीयं, पदानाञ्च सन्निहितार्थगामित्वं वर्तते। तथा च योगापेक्षया रूढ्या पदार्थोपस्थितिः शीघ्रं भवति। योगश्चेत् किञ्चित् चिन्तनीयं भवति, कथम् अत्र अवयवाः सन्ति, तेषां परस्परं कः अर्थः इत्यादि चिन्तनं कर्तव्यं भवति। रूढिस्थले तथा आवश्यकता नास्ति। रूढिस्थले साक्षात् तत्र पदार्थोपस्थितिः भवति इति कारणात् यदा पंकजपदं श्रूयते झटिति उपस्थितिः पद्मस्यैव वर्तते। उपस्थितत्वात् तद्विशेष्यकः एव पंकजनिकर्तृत्वप्रकारकः शाब्दबोधः भवति। तस्मात् कुमुदे बोधस्य प्रसक्त्यभावात् सः प्रयोगः यदि
एवमेव वारयितुं शक्यते चेत् अतिरिक्तः प्रतिबद्ध प्रतिबन्धकभावः न कल्पनीयः। तदेव उच्यते वस्तुतस्तु समुदायशक्त्युपस्थिते पद्मे अवयवार्थपङ्कजनिकर्तुः अन्वयबोधः भवति सान्निध्यात्। सन्निहितत्वं नाम किं? तदेव शीघ्रोपस्थितिकत्वं। शीघ्रम् उपस्थितिः वर्तते इति कारणात् उपस्थितं यत् तदादैव तत्र शक्ति शाब्दबोधः भवति। अन्यत्र विचारः एव न कर्तव्यः। पङ्कजनिकर्तृ किं कुमुदं वा मण्डूको वा इति विचारः एव न कर्तव्यः। यदुपस्थितं तत्र अन्वयः भवति, शाब्दबोधः भवति इति। तस्मादेव एवं प्रतिबद्ध प्रतिबन्धकभावः न स्वीकर्तव्यः इति। यत्र तु रूढ्यर्थस्य बाधः प्रतिसन्धीयते। इतः परं किमस्ति? परन्तु कदाचित् पद्मातिरिक्तेपि पङ्कजस्य प्रयोगः दृश्यते। तत्र का गतिः? तात्पर्यमस्ति। एवं प्रयोगः कर्तव्यः अस्ति, तत्र तात्पर्यमस्ति। तत्र किं क्रियते इति प्रश्नः। तस्य उत्तराणि अत्र उच्यन्ते। यत्र तु रूढ्यर्थस्य बाधः प्रतिसन्धीयते। रूढ्या यद्यपि पद्मस्य पूर्वम् उपस्थितिः जाता, परन्तु प्रबलेन प्रमाणेन बाधनिश्चयः अस्ति। अत्र पद्म न विवक्षितमस्ति इति बाधनिश्चयः अस्ति। तत्र का गतिः इत्युक्तौ तत्र विकल्पः क्रियते। यदि तादृशस्थले पङ्कजनिकर्तुः कुमुदत्वेन रूपेण बोधः यदि इष्टः, तर्हि पङ्कजपदस्य लक्षणा वक्तव्या। यदि कुमुदत्वेन बोधः नेष्टः पङ्कजनिकर्तृत्वेनैव, तर्हि अवयवशक्तिः अस्ति, कार्यं करोति, अवयवशक्त्या एव बोधः भवति। तत्र लक्षणायाः आवश्यकता नास्ति। रूढेस्तु बाधकमस्ति इति कारणात् रूढ्यर्थः न प्रतीयते, अवयवशक्तिः स्वकार्यं करोति। तर्हि कुमुदत्वेन शाब्दबोधे तात्पर्यमस्ति चेत् लक्षणा वक्तव्या, नास्ति चेत् न लक्षणा इति। तदेव उक्तं यत्र तु कुमुदत्वेन रूपेण बोधे न तात्पर्यज्ञानं पद्मत्वस्य च बाधः तत्र च अवयवशक्तिमात्रेण निर्वाहः इति। तत्र अतिरिक्तलक्षणादिकल्पनस्य आवश्यकता नास्ति, अवयवशक्त्या एव बोधः भवति। यतः तत्र विवक्षा का अस्ति? पङ्कजनिकर्तुः बोधः भवतु। तच्च पद्मन पद्मनः किं पद्म तद् न भवति, पद्म बाधितम् इति बाधनिश्चयः अस्ति। पद्म अत्र पङ्कजशब्देन न विवक्षितं, परन्तु पङ्कजनिकर्ता कश्चन विवक्षितः। तर्हि अन्यः यः अस्ति सः पङ्कजनिकर्तृत्वेनैव भासते, सः अवयवशक्त्या भासते, तत्र लक्षणायाः आवश्यकता नास्ति इति। यत्र तु स्थलपद्मादौ अवयवार्थबाधः, इदञ्च किमस्ति? स्थलपद्म यदि पद्मत्वजातिविशिष्टं तर्हि तत्र अवयवार्थस्य बाधः यदि वर्तते चेत् तत्र अवयवार्थः न प्रतीयते, समुदायशक्त्या एव पद्मत्वेन रूपेण तस्य बोधः। यदि स्थलपद्मविजातीयं पद्मत्वापेक्षया तर्हि तत्र तु लक्षणया एव प्रयोगः इति तत्र विवक्षा। तर्हि यत्र स्थलपद्मादौ अवयवार्थस्य बाधः तत्र समुदायशक्त्या पद्मत्वेन रूपेण बोधः। यदि तु स्थलपद्मविजातीयमेव तदा लक्षणैव, तादृशस्य लक्षणया एव बोधः इति योगरूढपदस्य विषये। यत्र तु यौगिकार्थरूढ्यार्थयोः स्वातन्त्र्येण बोधः, यत्र धर्मी एव भिन्नः भिन्नः अस्ति, अस्य एकशक्तिविशिष्टः अन्यः, अपरशक्तिविशिष्टश्च अन्यः, पृथक् पृथक् यत्र बोधः भवति तत्पदं भवति यौगिकरूढं। यथा उद्भिदादिपदं, तत्र हि उद्भेदनकर्ता तरुगुल्मादिः बुध्यते योगात्। उद्भेदनकर्ता इति अयं पदानां चतुर्विधः विभागः। तर्हि शाब्दबोधः कः इति दृष्टं, शाब्दबोधकारणानि कानि इति दृष्टं, शक्तिधियः सहकारित्वम् इति आदाय शक्तिधियः कथं सहकारित्वं, शक्तिश्च का वर्तते, तस्याश्च ग्रहः कथं भवति, सा कुत्र अस्ति इति दृष्ट्वा अन्ततो गत्वा पदानां चातुर्विधं दृष्टम् इत्युक्त्वा विरम्यते।
इदानीं भोजनार्थं विरामः। मध्याह्ने साक्षात् द्विवादने आरभ्यते। प्रथमतः द्विवादनतः त्रिवादनपर्यन्तं प्राचार्याणां परप्राचार्यैः पाठ्यते। अनन्तरं आदादिकत्रिवादनतः पञ्चवादनपर्यन्तं नवीनपल्लमहोदयैः पाठ्यते। तत्र तु प्रथमतः पूर्वपक्षवादी सिद्धान्तवादी इति